सौम्यजामातृयोगीन्द्र चरणाम्बुजषट्पदं देवराजगुरुं वन्दे दिव्यज्ञानप्रदं शुभम् अङ्के कवेरकन्यायास्तुङ्गे भुवनमङ्गले रङ्गे दाम्नि सुखासीनं वन्दे वरवरं मुनिम् मयि प्रविशति श्रीमन्मन्दिरं रङ्गशायिनः पत्युपदाम्बुजं द्रष्टुम् आयान्तम् अविधूरतः सुधानिधिमिव स्वैर्स्वीकृत उदग्रविग्रहं प्रसन्नार्कप्रतीकाश प्रकाशपरिवेष्टितम् पार्श्वतः पाणिपद्माभ्यां परिगृह्य भवत्प्रियौ विन्यस्यन्तं शनैरङ्घ्रि मृदुलौ मेदिनीतले आम्लानकोमलाकारम् आताम्रविमलाम्बरम् आपीनविपुलोरस्कम् आजानुभुजभूषणम् मृणालतन्तुसन्तानसंस्थानधवलद्विषा शोभितं यज्ञसूत्रेण नाभिबिम्बसनाभिना अम्बोजबीजमालाभिः अभिजातभुजान्तरम् ऊर्ध्वपुण्ड्रैरुपश्लिष्टम् उचितस्थानलक्षणैः काश्मीरकेसरस्तोमखडारस्निग्धरोचिषा स्कौशेयेन समिन्दानं स्कन्दमूलावलम्बिना मन्त्ररत्नानुसन्धान सन्ततस्फुरिताधरं तदर्थतत्त्वनिध्यान सन्नद्धपुलकोद्गमम् स्मयमानमुकाम्बोजं दयमानदृकञ्चलं मयि प्रसादप्रवणं मधुरोद्धारभाषणम् आत्मलाभात् परं किञ्चित् अन्यन्नास्तीति निश्चयात् अङ्गीकर्तुमिव प्राप्तम् अकिञ्चनमिमं जनम् भवन्तमेव निरन्तरं पश्यन् वश्येन चेतसा मुने वरवरस्वामिन् मुहुस्त्वामेव कीर्तयन् त्वदन्यविषयस्पर्श विमुखैरखिलेन्द्रियैः भवेयं भवदुःखानाम् असख्यानाम् अनास्पदम् परेद्युः पश्चिमे यामे यामिन्या समुपस्थिते प्रबुद्ध्य शरणं गत्वा परां गुरुपरम्परां दित्वा रहस्यत्रितयं तत्त्वयातात्म्यदर्पणं परव्यूहादिकान् पत्युप्रकारान् प्रणिधाय च ततः प्रत्युषसि स्नात्वा कृत्वा पौर्वाग्निकीः क्रियाः यतीन्द्रचरणद्वन्द्व प्रवणेनैव चेतसा अथ श्रीरङ्गनिधिं सम्यक् अभिगम्य निजं प्रभुं श्रीनिधानं शनैस्तस्य शोधयित्वा पदद्वयं ततस्तत्सन्निधिं स्तम्भमूलभूतलभूषणं प्राङ्मुखं सुखमासीनं प्रसादमधुरस्मितं भृत्यैः प्रियहितैकाग्रैः प्रेमपूर्वमुपासितं तत्प्रार्थनानुसारेण संस्कारान् संविधाय मे अनुकम्पापरिवाहैः अभिषेचनपूर्वकं दिव्यं पदद्वयं दत्वा दीर्घं प्रणमतो मम साक्षात् फलैकलक्ष्यत्व प्रतिपत्तिपवित्रितं मन्त्ररत्नं प्रयच्छन्तं वन्दे वरवरं मुनिम्
ततः सार्धं विनिर्गत्य भृत्यैः नित्यान्नपायिभिः श्रीरङ्गमङ्गलं द्रष्टुं पुरुषं भुजगेशयम् महती श्रीमती द्वारे गोपुरं चतुराननं प्रणिपत्य शनैरन्तः प्रविशन्तं भजामि तम् देवी गोदा यतिपतिः षट्द्वेषिणौ रङ्गशृङ्गं सेनानातो विहगवृषभः श्रीनिधिः सिन्धुकन्या भूमा नीला गुरुजनवृतः पूरुषश्चेत्यमीषाम् अग्रे नित्यं वरवरमुनेर्अङ्घ्रियुग्मं प्रपद्ये मङ्गलाशासनं कृत्वा तत्र तत्र यथोचितं दाम्नस्तस्माद् विनिष्क्रम्य प्रविश्य स्वं निकेतनम् अतः श्रीशैलनाथार्यनाम्नी श्रीमती मण्टपे तदङ्घ्रिपङ्कजद्वन्द्वच्छाया मध्यनिवासिनां तत्त्वं दिव्यप्रबन्धानां सारं संसारवैरिणां सरसं सरहस्यानं व्याचक्षाणं नमामि तम् ततः स्वच्चरणाम्बोजस्पर्शसम्पन्नसौरभैः पावनैरर्तिनस्तीर्थैः भावयन्तं भजामि तम् आराध्य श्रीनिधिं पश्चात् अनुयागं विधाय च प्रसादपात्रं मां कृत्वा पश्यन्तं भावयामि तं ततश्चेतः समाधाय पुरुषे पुष्करे क्षणे उतं सितकरद्वन्द्वम् उपविष्टम् उपह्वरे अब्जासनस्थम् अवधात सुजातमूर्तिम् आमीलिताक्ष अनुसंहितमन्त्ररत्नम् आनम्रमौलिभिः उपासितम् अन्तरङ्गैः नित्यं मुनिं वरवरं निभृतो भजामि अब्जासनस्थम् अवधात सुजातमूर्तिम् आमीलिताक्षम् अनुसंहितमन्त्ररत्नम् आनम्रमौलिभिः उपासितमन्तरङ्गैः नित्यं मुनिं वरवरं निभृतो भजामि ततः शुभाश्रये तस्मिन् निमग्नं निभृतं मनः यतीन्द्रप्रवणं कर्तुं यतमानं नमामि तम् ततः शुभाश्रये तस्मिन् निमग्नं निभृतं मनः यतीन्द्रप्रवणं कर्तुं यतमानं नमामि तम् इति पूर्वदिनचर्या समाप्तम्।